पूजाद्रव्यसमृद्धयो विरचिताः पूजां कथं कुर्महे पक्षित्वं पूजाद्रव्यसमृद्धयो विरचिताः पूजां कथं कुर्महे पक्षित्वं न च वा किटित्वमपि न प्राप्तं मया दुर्लभं पक्षित्वं न च वा किटि मपि न प्राप्तं मया दुर्लभं जाने मस्तकमङ्घ्रिपल्लवमुमाजाने न तेहं विभो जाने, जाने मस्तकमङ्घ्रिपल्लवमुमाजाने न तेहं विभो न ज्ञातं हि पितामहेन हरिणा तत्त्वेन तद्रूपिणा न ज्ञातं हि पितामहेन हरिणा तत्त्वेन तद्रूपिणा अशनं गरलं फणिकलापो वसनं अशनं गरलं फणिकलापो वसनं चर्म च वाहनं महोक्षः चर्म च वाहनं महोक्षः मम दास्यसि किं किमस्ति शम्भो मम दास्यसि किं किमस्ति शम्भो तव पादाम्बुजभक्तिमेव देहि तव पादाम्बुजभक्तिमेव देहि यदा कृताम्भोनिधिसेतुबन्धनः यदा कृताम्भोनिधिसेतुबन्धनः करस्थलाधः कृतपर्वताधिपः करस्थलाधः कृतपर्वताधिपः भवानि ते लङ्घितपद्मसंभवः भवानि ते लङ्घितपद्मसंभवः स्तदाशिवार्चास्तव भावनक्षमः स्तदाशिवार्चास्तव भावनक्षमः नतिभिर्नुतिभिस्त्वमीश पूजा नतिभिर्नुतिभिस्त्वमीश पूजा विधिभिर्ध्यान समादि विधिभिर्ध्यान तुष्टः, धनुषा मुसलेन चास्मभिर्वा धनुषा मुसलेन चास्मभिर्वा वदते प्रीतिकरं तथा करोमि वदते प्रीतिकरं तथा करोमि वचसाचरितं वदामि शम्भो वचसा चरितं वदामि शम्भो ते प्रसक्तः रहमुद्योगविधासु ते प्रसक्तः मनसा कृतिमीश्वरस्य सेवे मनसा कृतिमीश्वरस्य सेवे शिरसा चैव सदा शिवं नमामि शिरसा चैव सदा शिवं नमामि आद्या विद्या हृद्गता निर्गतासीत् आद्या विद्या हृद्गता निर्गतासीत् विद्याहृद्या हृद्गता त्वत्प्रसादात् विद्या हृदया हृद्गता त्वत्प्रसादात् सेवे नित्यं श्रीकरं त्वत्पादाब्जं सेवे नित्यं श्रीकरं त्वत्पादाब्जं भावे मुक्तेर्भाजनं राजमौले भावे मुक्तेर्भाजनं राजमौळे दूरीकृतानि दुरितानि दुरक्षराणि दूरीकृतानि दुरितानि दुरक्षराणि दौर्भाग्यदुःखदूरहं कृति दुर्वचांसि दौर्भाग्यदुःखदुरहं कृति दुर्वचांसि सारं त्वदीयचरितं नितरां पिबन्तम् सारं त्वदीयचरितं नितरां पिबन्तं गौरी समामिह समुद्धर सत्कटाक्षैः गौरी समामिह समुद्धर सत्कटाक्षैः सोमकलाधर मौळा कोमला सोमकलाधर मौळा कोमला घनकन्थरे महामहसि घनकन्थरे महामहसि स्वामिनि गिरिजानाथे मामका स्वामिनि गिरिजानाथे मामक हृदयं निरन्तरं रमतां हृदयं निरन्तरं रमतां सारसनाथे नयनेतावेव सारसनाते नयने तावेव करौ स एव कृतकृत्यः करौ स एव कृतकृत्यः याये यो भर्गं वद यायेयौ यो भर्गं वद तीक्षेते सदा च तस्मरति दीक्षेते सदा च तस्मरति अतिमृदुलौ मम चरणा अतिमृदुलौ मम चरणा वति कठिनं ते मनो भवानी सः वति कठिनं ते मनो भवानीस इति विचिकित्सां सन्त्यजसि वा इति विचिकित्सां सन्त्यजसि वा कथमासीत् गिरौ तथा प्रवेशः कथमासीत् गिरौ तथा प्रवेशः धैर्याङ्कुशेन निभृतं रभसा धैर्याङ्कुशेन निभृतं रभसा दाकृष्य भक्तिशृङ्खलया दाकृष्यभक्तिशृङ्खलया पुरहरचरणालाने ने हृदया पुरहरचरणालाने हृदया मदेभं बधान चिद्यं मदेभं बधान चिद्यन्त्रैः प्रचरत्यभितः प्रगल्भवृत्या प्रचरत्यभितः प्रगल्भवृत्या मदवानेश मनःकरी मदवानेश मनःकरि गरीयान् परिगृह्यनयेन भक्तिरज्वा परिगृह्यनयेन भक्तिरज्वा परमस्थाणुपदं दृढं नयामुं परमस्थाणुपदं दृढं नयामुम् सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सर्वालङ्कारयुक्ता ं सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्यां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषा विशेषामुपगतविनयां द्योतमानार्धरे रेखाम् उद्यद्भूषाविशेषामुपगतविनयां द्योतमानार्धरेखां कल्याणीं देवगौरीप्रिय मम कविता कन्यकां त्वं गृहाणा कल्याणीं देव गौरीप्रिय मम कविता कन्यकां त्वं गृहाणा इदं ते युक्तं वा परमशिवकारुण्यजलधे इदं ते युक्तं वा परमशिवकारुण्यजलधे गतौ तिर्यग्रूपं तव पदशिरो दर्शनधिया गतौ तिर्यग्रूपं तव पदशिरो दर्शनधिया हरिब्रह्माणौ तौ दिवि भुवि चरन्तौ श्रमयुतौ हरिब्रह्माणौ तौ दिवि भुवि चरन्तौ श्रमयुतौ कथं शम्भो शम्भोस्वामिन् कथय मम वेद्योऽसि पुरतः कथं स्वामिन् कथय मम वेद्योऽसि पुरतः स्तोत्रेणालमहं प्रवच्मि न मृषा देवाभिरिञ्च्यादय स्तोत्रेणालमहं प्रवच्मि न मृषा देवा विरिञ्च्यादयः स्तुत्यानां गणना प्रसङ्गसमये त्वामग्रगण्यं विदुः स्तुत्यानां गणना प्रसङ्गसमये त्वामग्रगण्यं विदुः माहात्म्याग्रविचारणप्रकरणे धान्या तुषस्तु तोमावत् माहात्म्याग्रविचारणप्रकरणे धान्या तुषस्तोमवद् धूतास्त्वां विदुरुत्तमोत्तमफलं शम्भो भवत्सेवकाः धूतास्त्वां विदुरुत्तमोत्तमफलं शम्भो भवत्सेवकाः